श्री गणेशाय नमः। श्री कृष्ण शरणाष्टकम्। द्विदलीकृत दृक्स्वास्यः पन्नगीकृत पन्नगः कृषीकृत कृशानुश्च श्रीकृष्णः शरणं मम। फलीकृत फलार्थी च कुत्सितीकृत कौरवः निर्वातीकृत वातारिः श्रीकृष्णः शरणं मम। कृतार्थीकृत कुन्तीजः प्रपूतीकृत पूतनः कलङ्कीकृत कंसादिः श्रीकृष्णः शरणं मम। सुखीकृत सुदामा च शङ्करीकृत शङ्करः क्षितीकृत सरिन्नाथः श्रीकृष्णः शरणं मम। छलीकृत बलेद्यौर्यो निधनीकृत धेनुकः कन्दर्पीकृत कुब्जादिः श्रीकृष्णः शरणं मम। महेन्द्रीकृत माहेयः शिथिलीकृत मैथिलः आनन्दीकृत नन्दाद्यः श्रीकृष्णः शरणं मम। वराकीकृत राकेशो विपक्षीकृत राक्षसः सन्तोषीकृत सद्भक्तः श्रीकृष्णः शरणं मम। जरीकृत जरासन्दः कमलीकृत कार्मुकः प्रभ्रष्टीकृत भीष्मादिः श्रीकृष्णः शरणं मम। श्रीकृष्णः शरणं ममाष्टकमिदं प्रोत्थाय यः सम्पठेत् स श्रीगोकुलनायकस्य पदवी संयाति भूमितले। पश्यत्येव निरन्तरं तरणिजातिरस्थकेली प्रभोः सम्प्राप्नोति तदीयतां प्रतिदिनम् गोपीशतैरावृताम्। द्विदलीकृत दृक्स्वास्यः पन्नगीकृत पन्नगः कृषीकृत कृशानुश्च श्रीकृष्णः शरणं मम। फलीकृत फलार्थी च कुत्सितीकृत कौरवः निर्वातीकृत वातारिः श्रीकृष्णः शरणं मम। कृतार्थीकृत कुन्तीजः प्रपूतीकृत पूतनः कलङ्कीकृत कंसादिः श्रीकृष्णः शरणं मम। सुखीकृत सुदामा च शङ्करीकृत शङ्करः क्षितीकृत सरिन्नाथः श्रीकृष्णः शरणं मम। छलीकृत बलेद्यौर्यो निधनीकृत धेनुकः कन्दर्पीकृत कुब्जादिः श्रीकृष्णः शरणं मम। महेन्द्रीकृत माहेयः शिथिलीकृत मैथिलः आनन्दीकृत नन्दाद्यः श्रीकृष्णः शरणं मम। वराकीकृत राकेशो विपक्षीकृत राक्षसः सन्तोषीकृत सद्भक्तः श्रीकृष्णः शरणं मम। जरीकृत जरासन्दः कमलीकृत कार्मुकः प्रभ्रष्टीकृत भीष्मादिः श्रीकृष्णः शरणं मम। श्रीकृष्णः शरणं ममाष्टकमिदं
प्रोत्थाय यः सम्पठेत् स श्रीगोकुलनायकस्य पदवी संयाति भूमितले। पश्यत्येव निरन्तरं तरणिजातिरस्थकेली प्रभोः सम्प्राप्नोति तदीयतां प्रतिदिनं गोपीशतैरावृताम्। द्विदलीकृतदृक्स्वास्यः पन्नगीकृतपन्नगः कृषीकृतकृशानुश्च श्रीकृष्णः शरणं मम। फलीकृतफलार्थी च कुत्सितीकृतकौरवः निर्वातीकृतवातारिः श्रीकृष्णः शरणं मम। कृतार्थी कृतकुन्तीजः प्रपूतीकृतपूतनः कलङ्की कृतकंसादिः श्रीकृष्णः शरणं मम। सुखी कृतसुदामा च शङ्करी कृतशङ्करः शितीकृतसरिन्नाथः श्रीकृष्णः शरणं मम। छलीकृतबलेर्द्यौर्यो निधनीकृतधेनुकः कन्दर्पीकृतकुब्जादिः श्रीकृष्णः शरणं मम। महेन्द्रीकृतमाहेयः शिथिलीकृतमैथिलः आनन्दीकृतनन्दाद्यः श्रीकृष्णः शरणं मम। वराकीकृतराकेशो विपक्षीकृतराक्षसः सन्तोषीकृतसद्भक्तः श्रीकृष्णः शरणं मम। जरीकृतजरासन्धः कमलीकृतकार्मुकः प्रभ्रष्टीकृतभीष्मादिः श्रीकृष्णः शरणं मम। श्रीकृष्णः शरणं ममाष्टकमिदं प्रोत्थाय यः सम्पठेत् स श्रीगोकुलनायकस्य पदवी संयाति भूमितले। पश्यत्येव निरन्तरं तरणिजातिरस्थकेली प्रभोः सम्प्राप्नोति तदीयतां प्रतिदिनं गोपीशतैरावृताम्। द्विदलीकृतदृक्स्वास्यः पन्नगीकृतपन्नगः कृषीकृतकृशानुश्च श्रीकृष्णः शरणं मम। फलीकृतफलार्थी च कुत्सितीकृतकौरवः निर्वातीकृतवातारिः श्रीकृष्णः शरणं मम। कृतार्थी कृतकुन्तीजः प्रपूतीकृतपूतनः कलङ्की कृतकंसादिः श्रीकृष्णः शरणं मम। सुखी कृतसुदामा च शङ्करी कृतशङ्करः शितीकृतसरिन्नाथः श्रीकृष्णः शरणं मम। छलीकृतबलेर्द्यौर्यो निधनीकृतधेनुकः कन्दर्पीकृतकुब्जादिः श्रीकृष्णः शरणं मम। महेन्द्रीकृतमाहेयः शिथिलीकृतमैथिलः आनन्दीकृतनन्दाद्यः श्रीकृष्णः शरणं मम। वराकीकृतराकेशो
विपक्षीकृत राक्षसः सन्तोषीकृत सद्भक्तः श्रीकृष्णः शरणं मम जरीकृत जरासन्दः कमलीकृत कार्मुकः प्रभ्रष्टीकृत भीष्मादिः श्रीकृष्णः शरणं मम श्रीकृष्णः शरणं ममाष्टकमिदं प्रोत्थाय यः सम्पठेत् स श्रीगोकुलनायकस्य पदवी संयाति भूमितले पश्यत्येव निरन्तरं तरणिजातिरस्थकेली प्रभोः सम्प्राप्नोति तदीयतां प्रतिदिनं गोपीशतैरावृताम् द्विदलीकृतदृक्स्वास्यः पन्नगीकृतपन्नगः कृषीकृतकृशानुश्च श्रीकृष्णः शरणं मम फलीकृतफलार्थी च कुत्सितीकृतकौरवः निर्वातीकृतवातारिः श्रीकृष्णः शरणं मम कृतार्थीकृतकुन्तीजः प्रपूतीकृतपूतनः कलङ्कीकृतकंसादिः श्रीकृष्णः शरणं मम सुखीकृतसुदामा च शङ्करीकृतशङ्करः क्षितीकृतसरिन्नाथः श्रीकृष्णः शरणं मम छलीकृतबलेर्द्यौर्यो निधनीकृतधेनुकः कन्दर्पीकृतकुब्जादिः श्रीकृष्णः शरणं मम महेन्द्रीकृतमाहेयः शिथिलीकृतमैथिलः आनन्दीकृतनन्दाद्यः श्रीकृष्णः शरणं मम वराकीकृतराकेशो विपक्षीकृतराक्षसः सन्तोषीकृतसद्भक्तः श्रीकृष्णः शरणं मम जरीकृतजरासन्दः कमलीकृतकार्मुकः प्रभ्रष्टीकृतभीष्मादिः श्रीकृष्णः शरणं मम श्रीकृष्णः शरणं ममाष्टकमिदं प्रोत्थाय यः सम्पठेत् स श्रीगोकुलनायकस्य पदवी संयाति भूमितले पश्यत्येव निरन्तरं तरणिजातिरस्थकेली प्रभोः सम्प्राप्नोति तदीयतां प्रतिदिनं गोपीशतैरावृताम् द्विदलीकृतदृक्स्वास्यः पन्नगीकृतपन्नगः कृषीकृतकृशानुश्च श्रीकृष्णः शरणं मम फलीकृतफलार्थी च कुत्सितीकृतकौरवः निर्वातीकृतवातारिः श्रीकृष्णः शरणं मम कृतार्थीकृतकुन्तीजः प्रपूतीकृतपूतनः कलङ्कीकृतकंसादिः श्रीकृष्णः शरणं मम सुखीकृतसुदामा च शङ्करीकृतशङ्करः क्षितीकृतसरिन्नाथः श्रीकृष्णः शरणं मम
छलीकृतबलेर्द्यौर्यो निधनीकृतधेनुकः कन्दर्पीकृतकुब्जादिः श्रीकृष्ण शरणं मम महेन्द्रीकृतमाहेयः शिथिलीकृतमैथिलः आनन्दीकृतनन्दाद्यः श्रीकृष्णः शरणं मम वराकीकृतराकेशो विपक्षीकृतराक्षसः सन्तोषीकृतसद्भक्तः श्रीकृष्णः शरणं मम जरीकृतजरासन्दः कमलीकृतकार्मुकः प्रभ्रष्टीकृतभीष्मादिः श्रीकृष्णः शरणं मम श्रीकृष्णः शरणं ममाष्टकमिदं प्रोत्थाय यः सम्पठेत् स श्रीगोकुलनायकस्य पदवी संयाति भूमितले पश्यत्येव निरन्तरं तरणिजातिरस्थकेली प्रभोः सम्प्राप्नोति तदीयतां प्रतिदिनं गोपीशतैरावृताम् द्विदलीकृतदृक्स्वास्यः पन्नगीकृतपन्नगः कृषीकृतकृशानुश्च श्रीकृष्णः शरणं मम फलीकृतफलार्थी च कुत्सितीकृतकौरवः निर्वातीकृतवातारिः श्रीकृष्णः शरणं मम कृतार्थीकृतकुन्तीजः प्रपूतीकृतपूतनः कलङ्कीकृतकंसादिः श्रीकृष्णः शरणं मम सुखीकृतसुदामा च शङ्करीकृतशङ्करः शितीकृतसरिन्नाथः श्रीकृष्णः शरणं मम छलीकृतबलेर्द्यौर्यो निधनीकृतधेनुकः कन्दर्पीकृतकुब्जादिः श्रीकृष्ण शरणं मम महेन्द्रीकृतमाहेयः शिथिलीकृतमैथिलः आनन्दीकृतनन्दाद्यः श्रीकृष्णः शरणं मम वराकीकृतराकेशो विपक्षीकृतराक्षसः सन्तोषीकृतसद्भक्तः श्रीकृष्णः शरणं मम जरीकृतजरासन्दः कमलीकृतकार्मुकः प्रभ्रष्टीकृतभीष्मादिः श्रीकृष्णः शरणं मम श्रीकृष्णः शरणं ममाष्टकमिदं प्रोत्थाय यः सम्पठेत् स श्रीगोकुलनायकस्य पदवी संयाति भूमितले पश्यत्येव निरन्तरं तरणिजातिरस्थकेली प्रभोः सम्प्राप्नोति तदीयतां प्रतिदिनं गोपीशतैरावृताम् द्विदलीकृतदृक्स्वास्यः पन्नगीकृतपन्नगः कृषीकृतकृशानुश्च श्रीकृष्णः शरणं मम फलीकृतफलार्थी च कुत्सितीकृतकौरवः निर्वातीकृतवातारिः श्रीकृष्णः शरणं मम
कृतार्थीकृतकुन्तीजः प्रपूतीकृतपूतनः कलङ्कीकृतकंसादिः श्रीकृष्णः शरणं मम सुखीकृतसुदामा च शङ्करीकृतशङ्करः क्षितीकृतसरिन्नाथः श्रीकृष्णः शरणं मम छलीकृतबलेर्द्यौर्यो निधनीकृतधेनुकः कन्दर्पीकृतकुब्जादिः श्रीकृष्णः शरणं मम महेन्द्रीकृतमाहेयः शिथिलीकृतमैथिलः आनन्दीकृतनन्दाद्यः श्रीकृष्णः शरणं मम वराकीकृतराकेशो विपक्षीकृतराक्षसः सन्तोषीकृतसद्भक्तः श्रीकृष्णः शरणं मम जरीकृतजरासन्धः कमलीकृतकार्मुकः प्रभ्रष्टीकृतभीष्मादिः श्रीकृष्णः शरणं मम श्रीकृष्णः शरणं ममाष्टकमिदं प्रोत्थाय यः सम्पठेत् स श्रीगोकुलनायकस्य पदवी संयाति भूमितले पश्यत्येव निरन्तरं तरणिजातिरस्थकेली प्रभोः सम्प्राप्नोति तदीयतां प्रतिदिनं गोपीशतैरावृताम्